ओम मुनित्रयं नमस्कृत्य दुत्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिः हृदिकं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अधिकथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र बुहादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे षट्षष्टितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र सर्वादौ अस्माभिः तत्र द्व्यशीतितमः धातुः स्रेकृ इति धातुः तस्य रूपाणि उक्तानि। ततः आरभ्य तत्र अग्रे स्रकि श्रकि श्लकि इति गत्यर्थकाः ये सन्ति धातवः तेषां रूपाणि उक्तानि। तदनन्तरं तत्र उक्तमेव त्रयः एषु नाम एषु पञ्चसु त्रयः दन्त्यादयः भवन्ति। द्वौ तालव्यादि अशोपदेशत्वाच्च तत्र षकारः न भवति धात्वादेः सह सिसेके इत्यादीनि रूपाणि भवन्ति। तानि क्रमशः अस्माभिः उक्तानि। तदनन्तरं शकिशङ्कायाम् इति पठितं। शङ्कते शशङ्के इत्यादीनि रूपाणि अत्र उक्तानि। ततः अकीलक्षणे इति धातुः पठितं। तस्य अङ्कते आनङ्के इति इमानि रूपाणि पठितानि उक्तानि। तदनन्तरं वकि कौटिल्ये इति तस्य वङ्कते इत्यादीनि रूपाणि उक्तानि। तदनन्तरं मकिमण्डने मङ्कते ककलौल्ये लौल्यं नाम गर्वश्चापल्यञ्च। तदनन्तरं तस्य तदेव ककते चकके इत्यादीनि रूपाणि उक्तानि। ततः कुक वृक आदाने इत्यादीनि रूपाणि उक्तानि। कोकते चुकुके इत्यादीनि रूपाणि साधितानि। वृक धातोः तु वर्कते वर्केते इत्यादीनि। लिटि च ववृके इति। ववृके इत्यत्र विशेषेण तत्र लघुवतगुणः न भवति। पूर्वविप्रतिषेधेन तत्र कित्वमेव भवति इत्येतदर्थम् एकं वार्तिकं तत्र पठितं। ऋतुपदेभ्यः लिटः कित्वं गुणात् पूर्वविप्रतिषेधेन इति। अतः तत्र ववृके इत्यत्र ऋवर्णस्य एव श्रवणं भवति इति। तदनन्तरं श्रकि इति च तत्र अस्माभिः पठितं धातुः पठितः। तस्य नैव वकि एतदनन्तरं श्वकि श्वकि इति धातुः गतपाठस्य अन्ते अस्माभिः पठितः। इतः अग्रे अस्माभिः पठनीयं वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। ककीति एते पञ्चदश धातवः आद्याश्चत्वारः इदितः द्वितीयो वकारादिः तृतीयस्तालव्यादिः पञ्चमषष्ठौ दशमाद्याश्चत्वारश्च ऋदितः दशमद्वादशौ इदुपधौ रघिलघिः इदितौ चतुर्थान्तौ कङ्कते इत्यादौ इदित्वान्नुम् इति। इतः अग्रे अस्माभिः पठनीयं वर्तते। अयञ्च अस्माकं क्रमे तत्र बुहादिप्रकरणस्य षट्षष्टितमः पाठः गतपाठः प्रवृत्तः। अधुना बुहादिप्रकरणस्यास्य तत्र सप्तषष्टितमः पाठः अग्रे आरब्धो भवति। तत्र गतपाठस्य अन्ते श्वकि इति धातुः सम्पन्नः खलु। स च धातुः तत्र षण्णवतितमः धातुः सम्पन्नः। इदानीम् अग्रे षण्णवतितमः इत्येव किल, नैव पञ्चनवतितमः। सत्यं, संख्या पूर्वमस्ति, धातुः अनन्तरं लिखितः वर्तते। षण्णवतितमः धातुः अधुना पठनीयः वर्तते। स च कः, त्रकी इति। यतोहि गत्यर्थकेषु एते पञ्चदश धातवः परिगणिताः आसन् खलु।
अतः तत्र अग्रिमः अधुना त्रकि इति धातुः वर्तते, तस्य रूपाणि वयं कथयामः। तत्र त्रङ्कते, त्रङ्केते, त्रङ्कन्ते, त्रङ्कसे, त्रङ्केथे, त्रङ्कध्वे, त्रङ्के, तत्त्रङ्के, एवं त्रङ्के लट् खलु, त्रङ्के, त्रङ्कावहे, त्रङ्कामहे, लिटि तत्त्रङ्के, एवं खलु। यतोहि तत्र हलादिशेषः इति भवति। तत्त्रङ्के, तत्त्रङ्काते, तत्त्रङ्किरे, तत्त्रङ्किषे, तत्त्रङ्काथे, तत्त्रङ्किध्वे, तत्त्रङ्के, तत्त्रङ्किपहे, तत्त्रङ्किमहे। सम्यक्। लुटि त्रङ्किता, त्रङ्कितारो, त्रङ्कितारः, त्रङ्कितासि, त्रङ्कितासे, त्रङ्कितासाथे, त्रङ्किताध्वे, त्रङ्किताहे, त्रङ्कितास्वहे, त्रङ्कितास्महे। सम्यक्। ततः अग्रे लृट् त्रङ्किष्यते, त्रङ्किष्येते, त्रङ्किष्यन्ते, त्रङ्किष्यसे, त्रङ्किष्येथे, त्रङ्किष्यध्वे, त्रङ्किष्ये, त्रङ्किष्यावहे, त्रङ्किष्यामहे। यतोहि इदित् अस्ति, अतः इदित्वात् अत्र नुम् अस्माभिः अवगन्तव्यः। सम्यक्। तदनन्तरं तत्र लोट्लकारः त्रङ्कतां, त्रङ्केतां, त्रङ्कन्तां, त्रङ्कस्व, त्रङ्केतां, त्रङ्कध्वं, त्रङ्कै, त्रङ्कावहै, त्रङ्कामहै। लङ्लकारः अत्रङ्कता, अत्रङ्केताम्, अत्रङ्कन्त, अत्रङ्कथाः, अत्रङ्केताम्, अत्रङ्कध्वम्, अत्रङ्के, अत्रङ्कावहि, अत्रङ्कामहि। ततः अग्रे विधिलिङ्लकारः त्रङ्केत, त्रङ्केयातां, त्रङ्केरन्, एवं खलु। त्रङ्केथाः, त्रङ्केयाथां, त्रङ्केध्वं, त्रङ्केय, त्रङ्केवहि, त्रङ्केमहि। आशीर्लिङ्लकार त्रङ्कीशिष्ट, त्रङ्कीषीयास्तां, त्रङ्कीषीध्वं, त्रङ्कीषीरन्, मध्यमपुरुषः। त्रङ्कीषीष्ठाः, त्रङ्कीषीयास्तां, त्रङ्कीषीध्वं, त्रङ्कीषीय, त्रङ्कीषीवहि, त्रङ्कीषीमहि। लुङ्लकारः अत्रङ्किष्ट, अत्रङ्किषाताम्, अत्रङ्किषत, अत्रङ्किष्ठाः, अत्रङ्किषाथाम्, अत्रङ्किध्वम्, अत्रङ्किषि, अत्रङ्किष्वहि, अत्रङ्किष्महि। लृङ्लकारः अत्रङ्किष्यत, अत्रङ्किष्येताम्, अत्रङ्किष्यन्त, अत्रङ्किष्यथाः, अत्रङ्किष्येथाम्, अत्रङ्किष्यध्वम्, अत्रङ्किष्ये, अत्रङ्किष्यावहि, अत्रङ्किष्यामहि। सम्यक्। अग्रे धातुः वर्तते ढौकृ खलु। त्रौकृ इति धातुद्वयं व्याख्याता तत्र एतद्विषये कथयन्नस्ति, परन्तु लिटि सह कथयन्नस्ति। अतः आदौ वयं ढौकृ इति धातुमादाय तत्र लटिरूपाणि वदामः। हृदित् अयं धातुः, एवं खलु। ढौकते, ढौकेते, ढौकन्ते, ढौकसे, ढौकेथे, ढौकध्वे, ढौके, ढौकावहे, ढौकामहे। गत्यर्थकः। चक्रण्ढौकसे इत्यत्र इति सन्धौ प्रयोगः श्रुतः किल, तत्र अयं धातुः। अस्तु। लिटि व्याख्याता कथयति अभ्यासे डस्य जष्ट्वे, एवं खलु। ढौक ढौक ए, ढौ ढौक ए, ढस्य जष्ट्वेन डकारः, नाम अभ्यासे चर्चा इत्यनेन जष्ट्वेन डकारः भवति। डौ ढौक ए, ओकारस्य ह्रस्वः उकारः इति उच्यते अग्रे। डुढौक ए, डुढौके इति रूपं तत्र सिद्धं भवति, एवं खलु। एवमेव त्रौकृ इत्यत्रापि समाना एव रीतिः। तत्रापि अभ्यासस्य, नाम तौ इति अवशिष्यते, तत्र अभ्यासस्य ह्रस्वत्वेन उकारः भवति, नाम औकारस्य स्थाने उकारः आगच्छति। एच इघ्रस्वादेशे इति सूत्रसाहाय्येन। सम्यक्। तर्हि तत्र नाम पञ्चदश धातून् परिगणय्य, नाम एतेषां धातूनां गणनां कृत्वा तदनन्तरम् अग्रे कथयति पश्यन्तु। अष्टोत्तरशतात् अग्रे पश्यन्तु। कङ्कतेति कक्की इत्यस्य एकं रूपं दत्तं। डुढौके, तुत्रौके एतस्य च
एकमेकं रूपम् अत्र दत्तं वर्तते, नाम धातुद्वयस्य एकमेकं रूपम् अत्र वर्तते दत्तं। सम्यक्। अतः तत्र रूपाणि अस्माभिः साधनीयानि वर्तन्ते। डुढौ के, डुढौ काते, डुढौ किरे, डुढौ किशे, डुढौ काथे, डुढौ किध्वे, डुढौ के, डुढौ किवहे, डुढौ किमहे। सम्यक्। अग्रे लुट्। ढौकिता, ढौकितारौ, ढौकितारः, ढौकितासे, ढौकितासाथे, ढौकिताध्वे, ढौकिताहे, ढौकितास्वहे, ढौकितास्महे। सम्यक्। तदनन्तरं लृट्। ढौकिष्यते, ढौकिष्येते, ढौकिष्यन्ते, ढौकिष्यसे, ढौकिष्येथे, ढौकिष्यध्वे, ढौकिष्ये, ढौकिष्यावहे, ढौकिष्यामहे। लोट्। ढौकतां, ढौकेतां, ढौकन्तां, ढौकस्व, ढौकेथां, ढौकध्वं, ढौकै, ढौकावहै, ढौकामहै। तदनन्तरं अग्रे ततः लङ्लकारः। अढौकता, अढौकेताम्, अढौकन्ता, अढौकथाः, अढौकेथाम्, अढौकध्वम्, अढौके, अढौकावहि, अढौकामहि। लिङ्लकारः। ढौकेता, ढौकेयातां, ढौकेरन्, ढौकेथाः, ढौकथाः। एवं खलु? नैव, विधिलिङ् खलु? ढौकेथाः, ढौकेयाथां, ढौकेध्वं, ढौकेय, ढौकेवहि, ढौकेमहि। आशीर्लिङ्गे ढौकिशीष्ट, ढौकिशीयास्तां, ढौकिशीरन्, ढौकिशीष्ठाः, ढौकिशीयास्थां, ढौकिशीध्वं, ढौकिशीय, ढौकिशीवहि, ढौकिशीमहि। लुङ्। अढौकिष्ट, अढौकिषाताम्, अढौकिषत, अढौकिष्ठाः, अढौकिषाथाम्, अढौकिढ्वम्, अढौकिषि, अढौकिष्वहि, अढौकिष्महि। सम्यक्। लृङ्। अढौकिष्यत, अढौकिष्येताम्, अढौकिष्यन्त, अढौकिष्यथाः, अढौकिष्येथाम्, अढौकिष्यध्वम्, अढौकिष्ये, अढौकिष्यावहि, अढौकिष्यामहि। सम्यक्। तदनन्तरं त्रौक्रि इति त्रौक् इति धातुः खलु अग्रे, तस्य रूपाणि लटि कथं? त्रौकते, त्रौकेते, त्रौकन्ते, त्रौकसे, त्रौकेथे, त्रौकध्वे, त्रौके, त्रौकावहे, त्रौकामहे। एवं खलु? लिटि तुत्रौके, मूलेपि एकं रूपं दत्तमस्ति खलु? तुत्रौके, तुत्रौकाते, तुत्रौकिरे, तुत्रौकिषे, तुत्रौकाथे, तुत्रौकिध्वे, तुत्रौके, तुत्रौकिवहे, तुत्रौकिमहे। लुटि त्रौकिता, त्रौकितारौ, त्रौकितारः, त्रौकितासे, त्रौकितासाथे, त्रौकिताध्वे, त्रौकिताहे, त्रौकितास्वहे, त्रौकितास्महे। तदनन्तरं अग्रे लृट्। त्रौकिष्यते, त्रौकिष्येते, त्रौकिष्यन्ते, त्रौकिष्यसे, त्रौकिष्येथे, त्रौकिष्यध्वे, त्रौकिष्ये, त्रौकिष्यावहे, त्रौकिष्यामहे। लोट्। त्रौकतां, त्रौकेतां, त्रौकन्तां, त्रौकस्व, त्रौकेथां, त्रौकध्वं, त्रौकैतौ, त्रौकावहै, त्रौकामहै। सम्यक्। ततः अग्रे तत्र कः लकारः? लङ्लकारः। अत्रौकता, अत्रौकेताम्, अत्रौकन्त, अत्रौकथाः, अत्रौकेथाम्, अत्रौकध्वम्, अत्रौकै। नैव, अत्रौके, अत्रौकावहि, अत्रौकामहि। विधिलिङ्लकारः। त्रौकेत, त्रौकेयातां, त्रौकेरन्, त्रौकेथाः, त्रौकेयाथां, त्रौकेध्वं, त्रौकै, त्रौकावहै। नैव, त्रौकेय, त्रौकेवहि, त्रौकेमहि। आशीर्लिङ्गे त्रौकिशीष्ट, त्रौकिशीयास्तां, त्रौकिशीरन्, त्रौकिशीष्ठाः, त्रौकिशीयास्थां, त्रौकिशीध्वं, त्रौकिशीय, त्रौकिशीवहि, त्रौकिशीमहि। लुङि अत्रौकिष्ट, अत्रौकिषाताम्, अत्रौकिषत, अत्रौकिष्ठाः, अत्रौकिषाथाम्, अत्रौकिढ्वम्, अत्रौकिषे, अत्रौकिष्वहि, अत्रौकिष्महि। लृङि अत्रौकिष्यत, अत्रौकिष्येताम्, अत्रौकिष्यन्त, अत्रौकिष्यथाः, अत्रौकिष्येथाम्, अत्रौकिष्यध्वम्, अत्रौकिष्ये, अत्रौकिष्यावहि, अत्रौकिष्यामहि। सम्यक्। ततः अग्रे त्रौक्रि एतस्मात् धातोः अनन्तरं तत्र श्वष्क इति धातुः वर्तते। तत्र
कश्चन विशेषः उच्यमानः वर्तते। व्याख्याता तस्मिन् विशेषे प्रवेशयन्नस्ति अस्मान् पश्यामः। अथ श्वष्कधातोः शोपदेशपरिगणनात्, एवं खलु पूर्वं शोपदेशत्वेन परिगणनं कारिकया अस्माभिः कृतं खलु। धात्वादेः शः सः इति सत्त्वे प्राप्ते आहा, सत्त्वं प्राप्तं भवति। अतः कथयति, किं कथयति, सुब्धात्विति मूले पश्यामः। तत्र वचनम् अस्ति एकं, वार्तिकमस्ति वा सामान्यं वचनं पश्यामः। सुब्धातुष्ठिवुष्वष्कतीनां सत्त्वप्रतिषेधो वक्तव्यः इति इत्यस्ति। नाम तत्र सुब्धातुः नाम नामधातवः अग्रे पठिष्यन्ते, अस्माकं नामधातुप्रकरणे पठिष्यन्ते सुब्धातवः, सुबन्ताः धातवः, एवं खलु। तत्र सुबन्ताः वर्तन्ते धातवः, अपि च ष्ठिवु एकः धातुः, श्वष्क इति च यः धातुः वर्तते, श्वष्कादिगणे ये धातवः पठिताः वर्तन्ते, तेषां धातूनां षकारस्य स्थाने सकारादेशः न भवति। नाम धात्वादेशः सः इत्यनेन, नाम शोपदेशत्वमस्ति चेदपि तेषां सकारादेशः न भवति। तेषां सत्त्वस्य प्रतिषेधः वक्तव्यः इत्युच्यते, एवं खलु। अतः प्रकृते आदिः यः षकारः वर्तते तस्य सत्त्वं न भवति। अतः अन्यथा श्वष्कते इति रूपं साधनीयं खलु। स्वष्कते इति अनिष्टं रूपं स्यात्, रूपं तु अपेक्षितं श्वष्कते इत्येव। सम्यक् इति अस्य वचनस्य अभिप्रायः। वार्तिकत्वेन इदं स्यात् इति चिन्तयामि अहं। वार्तिकमेव अस्ति। अग्रे उच्यते, नाम अस्य लटिरूपाणि आदौ कथयामः। तत्र लटिरूपाणि मूले लटः एकं क्रियापदं प्रदत्तं वर्तते, श्वष्कते इति। कथं तत्र नाम रूपाणि इति चेत् श्वष्कते, श्वष्केते, श्वष्कन्ते, श्वष्कसे, श्वष्केथे, श्वष्कध्वे, श्वष्के, श्वष्कावहे, श्वष्कामहे, लिटि शश्वष्के इति कथयति, एवं खलु हरादिशेषः। अतः प्रकृते षट्पूर्वाः खयः इति न भवति खलु। अतः षकारः एव अत्र आदिहल्त्वेन अवशिष्यते, शश्वष्के इति अस्ति, एवं खलु। अतः कथं रूपाणि, शश्वष्के, शश्वष्काते, शश्वष्किरे, शश्वष्किषे, शश्वष्काथे, शश्वष्किध्वे, शश्वष्के, शश्वष्किवहे, शश्वष्किमहे। सम्यक् सम्यक्तया कण्ठताल्वादीनाम् अपि व्यायामः भवति, आन्तरिकः प्राणायामः अपि एतादृशानां धातूनां रूपाणां कथनेन भवति। अतः नूनं भवन्तः एतद् नाम सर्वस्यापि धातोः रूपकथनं व्यर्थं तु न चिन्तयिष्यन्ति, यतोहि भवन्तः सर्वेपि विद्याव्यसनिनः इति कृत्वा नूनं प्रत्येकं धातोः रूपाणि भवन्तः अपि वदिष्यन्ति एव। अस्तु, तर्हि लुटि श्वष्किता, श्वष्कितारौ, श्वष्कितारः, श्वष्कितासे, श्वष्कितासाथे, श्वष्किताध्वे, श्वष्किताहे, श्वष्कितास्वहे, श्वष्कितास्महे। सम्यक्। तदनन्तरम् अग्रे लुट्, मया एवं लुटः उक्तानि खलु। इदानीं लृटः श्वष्किष्यते, श्वष्किष्येते, श्वष्किष्यन्ते, श्वष्किष्यसे, श्वष्किष्येथे, श्वष्किष्यध्वे, श्वष्किष्ये, श्वष्किष्यावहे, श्वष्किष्यामहे। लोट् श्वष्कतां, श्वष्केतां, श्वष्कन्तां, श्वष्कथाः, श्वष्केथां, नैव मध्यमपुरुषगतं श्वष्कस्व, श्वष्कस्व, एवं खलु। श्वष्कस्व, श्वष्केथां, श्वष्कध्वं, श्वष्कै, श्वष्कावहै, श्वष्कामहै, लङ्। अश्वष्कता, अश्वष्केताम्, अश्वष्कन्त, अश्वष्कथाः, अश्वष्केथाम्, अश्वष्कध्वम्, एवं खलु। अश्वष्के, अश्वष्कावहि, अश्वष्कामहि, लिङि।
श्वश्केता श्वश्केयातां श्वश्केरन् श्वश्केथाः श्वश्केयाथां श्वश्केध्वं श्वश्केय श्वश्केवहि श्वश्केमहि लिङि श्वश्क्यात् श्वश्क्यास्तां श्वश्क्यात् नैव तथा श्वश्किशीष्ट श्वश्किशीयास्तां श्वश्किशीरन् श्वश्किशीष्ठाः श्वश्किशीयास्थां श्वश्किशीध्वं श्वश्किशीय श्वश्किशीवहि श्वश्किशीमहि लुङि अश्वश्किष्ट अश्वश्किषाताम् अश्वश्किषत अश्वश्किष्ठाः अश्वश्किषाथाम् अश्वश्किध्वम् अश्वश्किषि अश्वश्किष्वहि अश्वश्किष्महि सम्यक्। तर्हि अस्य धातोः अपि रूपाणि जातानि। व्याख्याता अत्र किञ्चित् इतोपि कथयति संयुक्तहल्मध्यस्थत्वात् एत्वाभ्यासलोपो न संयोगात् परत्वेन लिटः कित्वा भावाच्च। श्वश्क नाम श क अनयोः संयोगः वर्तते, अतः परतः विद्यते यः लिट् तस्य कित्वं न भवति। किञ्च संयुक्तहल्मध्यस्थः अत्र अकारोऽपि नास्ति। श्वश्क पूर्वमपि संयोगः वर्तते, परतः अपि संयोगः वर्तते, अतः एत्वाभ्यासलोपो तु अत्र नैव शङ्कनीयौ इति भावः। सम्यक्। अग्रे कथयति अत्र तृतीयः दन्त्यादिः इत्येके नाम केचन आचार्याः अयं दन्त्योऽपि वर्तते धातुः इति कथयन्ति। एके नाम अन्ये विद्वांसः। एकशब्दः अन्यार्थे बहुवचने अपि शक्यः प्रयोक्तुं। संख्यावाचकः यदि एकशब्दः तस्य एव एकवचनत्वं तत्र भवति इति भावः। सम्यक्। तथा च तत्र उच्यते कथयति तथा च स्वश्कते इति रूपम्। एवं खलु कथयति केवलदन्त्यपरकः सादित्वाभावेन शोपदेशत्वाभावः इति। नाम केवलदन्त्यपरकः एषः यदि तर्हि सादित्वाभावेन नाम सादित्वम् अस्य न भवति। सादित्वाभावेन शोपदेशत्वाभावः शोपदेशत्वम् अपि अस्य न भवति। किं स्वारस्यम् अस्याः पङ्क्तेः नाम तत्र येषां नाम केषाञ्चन मते अयं सादिरपि भवति इति खलु उक्तम्। अयं तृतीयो दन्त्यादिः इत्येके नाम इति केचन कथयन्ति। तत्र कथयन्नस्ति तथा च स्वश्कते इति रूपम् इति तु ज्ञातम्। अग्रे कथयति केवलदन्त्यपरकः सादित्वाभावेन केवलदन्त्यपरकः नाम दन्त्यः परः यस्मात् एवं किल सादित्वाभावेन नाम सादित्वं तस्य न भवति। शोपदेशत्वाभावः नाम सादित्वाभावात् शोपदेशत्वाभावः नाम सादित्वं तस्य न भवति इति कृत्वा शोपदेशत्वमपि तस्य न भवति इति। पङ्क्तेः अर्थः अवगतो वा? मम बुद्धौ न प्रविशन्नस्ति। अस्तु पुनः पठामि। केवलदन्त्यपरकः पूर्वं सम्बन्धः कः वर्तते? पूर्वमुक्तं खलु संयोगात् नैव किमुक्तं नाम केषाञ्चन मध्ये अयं सादिः वर्तते, दन्त्यादिः वर्तते। सम्यक्। तर्हि केवलदन्त्यपरकः इति व्याख्याता केवलदन्त्यपरकसादित्वाभावेन इति एकमेव पदं वर्तते। अन्यथा परक एतस्मात् अनन्तरं विसर्गः न श्रूयमाणः अस्ति खलु। अतः केवलदन्त्यपरकसादित्वाभावेन खलु नाम केवलदन्त्यः अयं वर्तते इति कृत्वा अस्य सादित्वं न भवति। दन्त्यपरकत्वेन सादित्वं कथं न भवति? केवलदन्त्यपरकसादित्वाभावेन तथा नाम केवलदन्त्यपरकः अयं धातुः अतः अस्य सादित्वं न भवति। सादित्व अभावेन शोपदेशत्वाभावः। इदं प्रायः कस्मिन् विषये उक्तम् इति न ज्ञायते, यद्यपि विषयः स्पष्टः एव वर्तते। नाम सरलया भाषया उक्तं वर्तते, परन्तु मूलातिरिक्तः कः अभिप्रायः व्याख्यात्रा अत्र वक्तुम् इष्यमाणः अस्ति इति द्रष्टव्यमस्ति। एवम् अधुना मया तत्र स्वारस्यम् अवगतं। पूर्वं दन्त्याजन्तसादयः इति उक्तं खलु कारिकायां। नाम तत्र परतः
नाम सकारात् परतः केवलः दन्त्यः वर्णः एव अपेक्षितः। दन्त्योष्ठज वकारस्य दन्तोष्ठम् इति उच्यते खलु। दन्तोष्ठजः नापेक्षितः। अत्र तु यदि सादित्वम् अस्य वर्तते तर्हि तु सकारात् परतः दन्त्योष्ठजः वर्तते वकारः। अपेक्षितः कीदृशः? केवलः दन्त्यः एव अपेक्षितः। तदा एव तस्य शोपदेशत्वं मन्तव्यम्, अन्यथा न इत्युच्यते। अतः इदानीं मम बुद्धौ एषा पङ्क्तिः प्रविष्टा, मन्ये भवद्भिरपि अवगतं स्यात्। तदेव उक्तं, केवलदन्त्यपरकसादित्वाभावेन शोपदेशत्वाभावः इति उक्तं। सम्यक्। अग्रे कथयति, टेकते इति। पश्यामः। ततः पूर्वम् अन्येपि धातवः सन्ति खलु। एवं श्वश्क इति धातोः रूपाणि एतावता उक्तानि सन्ति खलु। इदानीं वस्क् इति अस्ति खलु अग्रे, तस्यापि रूपाणि खलु वक्तव्यानि। अतः पश्यामः, तस्यापि एकवारं रूपाणि वदामः। तर्हि वस्कते, वस्कधातोः रूपाणि तत्र वस्कते, वस्केते, वस्कन्ते इत्येवमेव किल भवेयुः। मध्यमपुरुषे वस्केथे, वस्कते, वस्केते, वस्कन्ते, वस्कसे, वस्केथे, वस्कध्वे, वस्के, वस्कावहे, वस्कामहे। सम्यक्। लृटि तत्र तदेव अभ्यासकार्यं सर्वं कृत्वा द्वित्वादिकं विधाय ववस्के, ववस्के, ववस्काते, ववस्किरे, ववस्किषे, ववस्काथे, ववस्किध्वे, ववस्किषे, ववस्किषे, ववस्किवहे, ववस्किमहे। सम्यक्। लुटि वस्किता, वस्कितारो, वस्कितारः, वस्कितासे, वस्कितासाथे, वस्किताध्वे, वस्किताहे, वस्कितासाथे, वस्कितास्वहे, वस्कितास्महे। सम्यक्। तदनन्तरं लृट् वस्किष्यते, वस्किष्येते, वस्किष्यन्ते, वस्किष्यसे, वस्किष्येथे, वस्किष्यध्वे, वस्किष्ये, वस्किष्यावहे, वस्किष्यामहे। लङ् नैव, लृटः अनन्तरं लोट्। वस्कतां, वस्केतां, वस्कन्तां, वस्कस्व, वस्केथां, वस्कध्वं, वस्कै, वस्कावहै, वस्कामहै। सम्यक्। तदनन्तरं ततः परम् अग्रे लङ्लकारः खलु। अवस्कत, अवस्केताम्, अवस्कन्त, अवस्कथाः, अवस्केथाम्, अवस्कध्वम्, अवस्के, अवस्कावहि, अवस्कामहि। ततः लिङ् वस्केत, वस्केयातां, वस्केरन्, वस्केथाः, वस्केयाथां, वस्केध्वं, वस्के य, वस्केवहि, वस्केमहि। सम्यक्। आशीर्लिङ्गे वस्किशीष्ट, वस्किषीयास्तां, वस्किषीरन्, वस्किशीष्ठाः, वस्किषीयास्थां, वस्किषीध्वं, वस्किषीय, वस्किषीवहि, वस्किषीमहि। लुङ् अवस्किष्ट, अवस्किषाताम्, अवस्किषत, अवस्किष्ठाः, अवस्किषाथाम्, अवस्किध्वम्, अवस्किषि, अवस्किष्वहि, अवस्किष्महि। सम्यक्। ततः लृङ् अवस्किष्यत, अवस्किष्येताम्, अवस्किष्यन्त, अवस्किष्यथाः, अवस्किष्येथाम्, अवस्किष्यध्वम्, अवस्किष्ये, अवस्किष्यावहे, अवस्किष्यामहे। वहि अवस्किष्यावहि, अवस्किष्यामहि। एवं खलु। यतोहि ङित्वात् एत्वं न, टित्वादेव एत्वं भवति, नाम टिल्लकारेषु एव एत्वम् अस्तु। अग्रे वर्तते मूले मस्क धातुः। सम्यक्। एते सर्वेपि गत्यर्थकाः सन्ति इत्यपि वयं जानीमः। अतः कथं तत्र रूपाणि? मस्कते, मस्केते, मस्कन्ते, मस्कसे, मस्केथे, मस्कध्वे, मस्के, मस्कावहे, मस्कामहे। एवं खलु। ततः ममस्के, ममस्काते, ममस्किरे, ममस्किषे, ममस्काथे, ममस्किध्वे, ममस्के, ममस्किवहे, ममस्किमहे। लुटि मस्किता, मस्कितारो, मस्कितारः, मस्कितासे, मस्कितासाथे, मस्किताध्वे, मस्किताहे, मस्कितास्वहे, मस्कितास्महे। लृटि मस्किष्यते, मस्किष्येते, मस्किष्यन्ते, मस्किष्यसे, मस्किष्येथे, मस्किष्यध्वे, मस्किष्ये, मस्किष्यावहे, मस्किष्यामहे। लोटि मस्कतां, मस्केतां, मस्कन्तां, मस्कथां, मस्कस्व, मस्केथां, मस्कध्वं, मस्कै, मस्कावहै, मस्कामहै। सम्यक्। तदनन्तरं
लोटः अनन्तरं लङ् अमस्कतां नैव अमस्कत अमस्केता अमस्कत अमस्केताम् अमस्कन्त अमस्कथाः अमस्केताम् अमस्कध्वम् अमस्के अमस्कावहि अमस्कामहि सम्यक् लिङि मस्केत मस्केयातां मस्केरन् मस्केथाः मस्केयाथां मस्केध्वं मस्कै मस्क नैव मस्केय मस्केवहि मस्केमहि आशीर्लिङि मस्किशीष्ट मस्किषीयास्तां मस्किषीरन् मस्किशीष्ठाः मस्किषीयास्थां मस्किषीध्वं मस्किषीय मस्किषीवहि मस्किषीमहि आशीर्लिङ्गः अनन्तरं तत्र लुङ् एवं लुङ् अमस्किष्ट अमस्किषाताम् अमस्किषत अमस्किष्ठाः अमस्किषाथाम् अमस्किड्ध्वम् अमस्किषि अमस्किष्वहि अमस्किष्महि ततः लृङ्लकारः अमस्किष्यत अमस्किषेताम् अमस्किष्यन्त अमस्किष्यथाः अमस्किषेथाम् अमस्किष्यध्वम् अमस्किष्ये अमस्किष्यावहि अमस्किष्यामहि सम्यक् अग्रे धातुः वर्तते टिकृ तदनन्तरं टीकृ तदनन्तरं तीकृ अस्तु टिकृ इति विषये तत्र एतस्य धातोः एकं रूपं मूले ददाति किं टेकते व्याख्याता तत्र कथयति टेकते इति लघुपदगुणः टिक् इति भवति खलु टिकृ इति कथं तत्र टिकृ इत्यतः लटिति विषपि पुगन्धलघुपदस्य चैतन्येन गुणः भवति अतः टेकते इति रूपं भवति सम्यक् अतः टेकते टेकेते टेकन्ते टेकसे टेकेथे टेकध्वे टेके टेकावहे टेकामहे तदनन्तरं तत्र लिट् लकारः खलु आं लघुपदगुणः भवति तदनन्तरं तद् द्वित्वादिकं विधाय अभ्यासह्रस्वः एवं किल एचिघ्रस्वादेशे इत्यनेन अभ्यासे ह्रस्वः लप्स्यते अतः टिटेके एवं खलु टिटेके इति भवेत् वा अथवा टिटिके इति भवेत् तत्र लिटि परतः गुणः नाम कित्वं विधीयते खलु सत्यं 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 लिटः कित्वम् अस्ति असंयोगात् लिट् कित् अतः प्रकृते लघुपदगुणः न भविष्यति लिटि अतः टिटिके टिटिकाते टिटिकिरे टिटिकिषे टिटिकाथे टिटिकिध्वे टिटिके टिटिकिवहे टिटिकिमहे एवं खलु नाम श्रोतुम् उत्तमानि श्रूयन्ते नाम तत्र विशेषेण वर्णप्रासैव दृश्यते अस्तु लुटि लुटि तु लघुपदगुणः भविष्यति एवं किल एवं टेकिता टेकितारो टेकितारः एवं खलु टेकितासे टेकितासाथे टेकिताध्वे टेकिताहे टेकितास्वहे टेकितास्महे लृटि टेकिष्यते टेकिष्येते टेकिष्यन्ते टेकिष्यसे टेकिष्येथे टेकिष्यद्वे टेकिष्ये टेकिष्यावहे टेकिष्यावहे टेकिष्यामहे लोटि टेकतां टेकेतां टेकन्तां टेकस्व टेकेथां टेकध्वं टेके टेकावहे टेके टेकै टेकावहै टेकामहै लङ् अटेकत अटेकेताम् अटेकन्त अटेकथाः अटेकेथाम् अटेकध्वम् अटेके अटेकावहि अटेकामहि एवं खलु तदनन्तरं विधिलिङ् टेकेत टेकेयातां टेकेरन् टेकेथाः टेकेयाथां टेकेध्वं टेकेय टेकेवहि टेकेमहि आशीर्लिङ् टेकिशिष्ट टेकिषीयास्तां टेकिशीरन् टेकिशीष्ठाः टेकिषीयास्थां टेकिशीध्वं टेकिषीय टेकिषीवहि टेकिषीमहि लुङ् अटेकिष्ट अटेकिषाताम् अटेकिषत अटेकिष्ठाः अटेकिषाथाम् अटेकिध्वम् अटेकिषि अटेकिष्वहि अटेकिष्महि सम्यक् लृङि अटेकिष्यत अटेकिष्येताम् अटेकिष्यन्त अटेकिष्यथाः अटेकिष्येथाम् अटेकिष्यध्वम् अटेकिष्ये अटेकिष्यावहि अटेकिष्यामहि सम्यक् तदनन्तरं टीकृ इति सम्यक् तत्र उच्यते
मूले सोऽपि गत्यर्थकः एव खलु। सः लघुपदः न दीर्घोपदः वर्तते। तदेव कथयति व्याख्याता दीर्घोपदत्वान्न गुणः अतः मूले टीकते इति रूपम् उक्तं। सम्यक्। तर्हि कथं रूपाणि? टीकते, टीकेते, टीकन्ते, टीकसे, टीकेथे, टीकध्वे, टीके, टीकावहे, टीकामहे, लिटि, टिटीके, एवं खलु। एवं रूपाणि। टीकृ इत्यस्य तु टिटिके इति आसीत्, परन्तु अत्र टिटीके इति। टिटीके, टिटीकाते, टिटीकिरे, एवं खलु। टिटीकिषे, टिटीकाथे, टिटीकिद्वे, टिटीके, टिटीकीवहे, न टिटीके, टिटीकिवहे, टिटीकिमहे, एवं खलु। अग्रे टीकिता, टीकितारौ, टीकितारः, नाम लुट् लुट् आरब्धः। एवं टीकिता, टीकितारौ, टीकितारः, टीकितासे, टीकितासाथे, टीकिताध्वे, टीकिताहे, टीकितास्वहे, टीकितास्महे, लृट् टीकिष्यते, टीकिष्येते, टीकिष्यन्ते, टीकिष्यसे, टीकिष्येथे, टीकिष्यध्वे, टीकिष्ये, टीकिष्यावहे, टीकिष्यामहे, लोट् टीकतां, टीकेतां, टीकन्तां, टीकस्व, टीकेतां, टीकध्वं, टीकै, टीकावहै, टीकामहै, लङ् अटीकत, अटीकेताम्, अटीकन्त, अटीकथाः, अटीकेथाम्, अटीकध्वम्, अटीके, अटीकावहे, अटीकावहि, अटीकामहि, विधिलिङ्। टीकेत, टीकेयातां, टीकेरन्, टीकेथाः, टीकेयाथां, टीकेध्वं, टीकेय, टीकेवहि, टीकेमहि, आशीर्लिङ्। टीकिशिष्ट, टीकिषियास्तां, टीकिषीरन्, टीकिशिष्ठाः, टीकिषियास्थां, टीकिषीध्वं, टीकिषीय, टीकिषीवहि, टीकिषीमहि, सम्यक्। तदनन्तरं टीकिषीमहि इति जातं खलु। आं, ततः परं लृङ् नैव लुङ् अटीकिष्ट, अटीकिषाताम्, अटीकिषत, अटीकिष्ठाः, अटीकिषाथाम्, अटीकिड्ध्वम्, अटीकिषि, अटीकिष्वहि, अटीकिष्महि। अधुना लृङ् लकारे अटीकिष्यत, अटीकिष्येताम्, अटीकिष्यन्त, अटीकिष्यथाः, अटीकिष्येथाम्, अटीकिष्यध्वम्, अटीकिष्ये, अटीकिष्यावहि, अटीकिष्यामहि, सम्यक्। तदनन्तरं तत्र अग्रे व्याख्याता कथयति एवं तेकते तीकते इति मूले पश्यामः। टीकृ एतदनन्तरं तिकृ तीकृ इति धातुद्वयं वर्तते। अस्य एतद् धातुद्वयसम्बद्धरूपाणि अपि साधयामः, सम्यक्। तर्हि तिकृ वर्तते, तद् तेकते तीकते इति खलु उक्तं। नाम तेकते इत्यत्र लघुपदगुणः भवति, तीकते इत्यत्र लघुः नास्ति, उपधाभूतः, अतः तत्र गुणप्रसङ्गोऽपि नास्ति, तत्र दीर्घ एव भवति इति च अस्ति खलु। अतः तिकृ इति धातोः रूपाणि तेकते, तेकेते, तेकन्ते, तेकसे, तेकेथे, तेकध्वे, तेके, तेकावहे, तेकामहे, सम्यक्। तदनन्तरम् अग्रे लिट्, एवं खलु। तितिके एवं भविष्यति किल। तितिके, तितिकाते, तितिकिरे, तितिकिषे, तितिकिषे, तितिकाथे, तितिकिध्वे, तितिके, तितिकिवहे, तितिकिमहे, लुटि। अत्र गुणः भविष्यति, एवं खलु। तेकिता, तेकितारौ, तेकितारः, तेकितासे, तेकितासाथे, तेकिताध्वे, तेकिताहे, तेकितास्वहे, तेकितास्महे, सम्यक्। तदनन्तरं तेकिष्यते, तेकिष्येते, तेकिष्यन्ते, तेकिष्यसे, तेकिष्येथे, तेकिष्यध्वे, तेकिष्ये, तेकिष्यावहे, तेकिष्यामहे, लोट्। तेकतां, तेकेतां, तेकन्तां, तेकस्व, तेकेथां, तेकध्वं, तेकै, तेकावहै, तेकामहै, लङ् अतेकत, अतेकत, अतेकेताम्, अतेकन्त, एवं खलु। अतेकथाः, अतेकेथाम्, अतेकध्वम्, अतेके, अतेकावहि, अतेकामहि, विधिलिङ्। तेकेत, तेकेयातां, तेकेरन्, तेकेथाः, तेकेयाथां, तेकेध्वं, तेकै, तेकेय, तेकेवहि, तेकेमहि, आशीर्लिङ्। तेकिशिष्ट, तेकिषियास्तां, तेकिषीरन्,
ते किशिष्ट ते किशियास्तां ते किशिरन् ते किशिष्ठाः ते किशियास्तां ते किशिध्वं ते किशीय ते किशीवहि ते किशीमहि लुङ् अते किष्ट अते किषाताम् अते कि लुङ् खलु अते किष्ट अते किषाताम् अते किषत अते किष्ठाः अते किषाताम् अते किष्ठ्वम् अते किषि अते किष्वहि अते किष्महि आशीर्लिङ्गि नैव लृङ् लकारे अन्तिमे लृङि अते किष्यत अते किष्येताम् अते किष्यन्त अते किष्यथाः अते किष्येताम् अते किष्यध्वम् अते किष्ये अते किष्यावहि अते किष्यामहि सम्यक् तीकृ इति वर्तते नाम दीर्घोपधः एवं खलु तत्र तु तीकते तीकेते तीकन्ते तीकसे तीकेथे तीकध्वे तीके तीकावहि तीकावहे तीकामहे लिटि तितीके तितीकाते तितीकिरे तितीकिषे तितीकाथे तितीकिध्वे खलु तितीके तितीकिवहे तितीकिमहे इति लिटि अग्रे लुट् तीकिता तीकितारो तीकितारः तीकितासे तीकितासाथे तीकिताध्वे तीकिता हे तीकितास्वहे तीकितास्महे अग्रे तत्र आम् लृट् तीकिष्यते तीकिष्येते तीकिष्यन्ते एवं खलु गुणः न भवति अत्र अतः तीकिष्यसे तीकिष्येथे तीकिष्यध्वे तीकिष्ये तीकिष्यावहे तीकिष्यामहे लोट् तीकतां तीकेतां तीकन्तां तीकस्व तीकेतां तीकध्वम् तीकै तीकावहै तीकामहै लङ् अतीकत अतीकेताम् अतीकन्त अतीकथाः अतीकेताम् अतीकध्वम् अतीके अतीकावहि अतीकामहि सम्यक् तदनन्तरं तत्र अग्रे कः लकारः विधिलिङ्गलकारः तीकेत तीकेयातां तीकेरन् तीकेथाः तीकेयाथां तीकेध्वं तीकेय तीकेवहि तीकेमहि आशीर्लिङ् तीकिशिष्ट तीकिषीयास्तां तीकिषीरन् तीकिशिष्ठाः तीकिषीयास्तां तीकिषीध्वं तीकिषीय तीकिषीवहि तीकिषीमहि लुङ् अतीकिष्ट अतीकिषाताम् अतीकिषत अतीकिष्ठाः अतीकिषाथाम् अतीकिष्ठ्वम् अतीकिषि अतीकिष्वहि अतीकिष्महि आशीर्लिङ् अतीकिष्यत अतीकिष्येताम् अतीकिष्यध्वम् अतीकिष्यन्त मध्यमपुरुषे अतीकिष्यथाः अतीकिष्येताम् अतीकिष्यध्वम् अतीकिष्ये अतीकिष्यावहि अतीकिष्यामहि सम्यक् इति तीकृ इति धातोः रूपाणि अग्रे व्याख्याता कथयति रङ्घते लङ्घते इति त्वान्नं मूले पश्यन्तु तत्र तीकृ एतद् धातोः अनन्तरं रघि लघि इति वर्तते खलु तत्र लघिविषये उच्यते मूले व्याख्यायाञ्च परन्तु रघिविषये व्याख्यायां कथयन्नस्ति रङ्घते नाम इति त्वान्नं भवति इति भावः तर्हि रघि इति धातोः आदौ रूपाणि अत्र वदामः एवं खलु गत्यर्थकः च अयं धातुः तर्हि कथं रूपाणि तदेव रङ्घते रङ्घेते रङ्घन्ते रङ्घसे रङ्घेथे रङ्गध्वे रङ्घे रङ्घावहे रङ्घामहे सम्यक् लिटि कथं ररङ्घे ररङ्घाते ररङ्घिरे ररङ्घिषे ररङ्घाथे ररङ्गिध्वे ररङ्गे ररङ्गिषे ररङ्गे ररङ्गिवहे ररङ्गिमहे सम्यक् अग्रे लुट् रङ्घिता रङ्घितारो रङ्घितारः रङ्घितासे रङ्घितासाथे रङ्घिताध्वे रङ्घिताहे रङ्घितास्वहे रङ्घितास्महे सम्यक् तदनन्तरं लृट् रङ्घिष्यते रङ्घिष्येते रङ्घिष्यन्ते रङ्घिष्यसे रङ्घिष्येथे रङ्घिष्यध्वे रङ्घिष्ये रङ्घिष्यावहे रङ्घिष्यामहे तदनन्तरं लोट् रङ्घतां रङ्घेतां रङ्घन्तां रङ्घस्व रङ्घेथां रङ्घत्वं रङ्घैरङ्घावहै रङ्घामहि लङ् अरङ्घत अरङ्घेताम् अरङ्घन्त अरङ्घथाः अरङ्घेथाम् अरङ्घत्वम् अरङ्घे अरङ्घावहि अरङ्घामहि विधिं रङ्घेत रङ्घेयातां रङ्घेरन् रङ्घेथाः
रङ्घेयाथां रङ्घेत्वं रङ्घेय रङ्घेवहि रङ्घेमहि आशीर्लिङ् रङ्घिषीष्ठ रङ्घिषीयास्तां रङ्घिषीरन् रङ्घिषीष्ठाः रङ्घिषीयास्थां रङ्घिषीरन् रङ्घिषीध्वम् इति उत्तमपुरुषे रङ्घिषीय रङ्घिषीवहि रङ्घिषीमहि सम्यक्। अग्रे लुङ् अरङ्घिष्ठ अरङ्घिषाताम् अरङ्घिषत अरङ्घिष्ठाः अरङ्घिषाथाम् अरङ्घिध्वम् अरङ्घिषि अरङ्घिष्वहि अरङ्घिष्महि सम्यक्। तदनन्तरं लृङ् अरङ्घिष्यत अरङ्घिष्येताम् अरङ्घिष्यन्त अरङ्घिष्यथाः अरङ्घिष्येथाम् अरङ्घिष्यत्वम् अरङ्घिष्ये अरङ्घिष्यावहि अरङ्घिष्यामहि सम्यक्। इति रघि इति धातोः विषये विशेषः दृष्टः। अग्रे लघि इति अस्ति, तत्रापि इति त्वान्नुम् इति भविष्यति भवति, परन्तु ततः पूर्वं कश्चन विषयः तत्र उच्यमानः वर्तते, नाम अर्थविषये उच्यमानं वर्तते। लघि इति गत्यर्थकेषु खलु पठितः। व्याख्याता तत्र कथयति लघिर्भोजननिवृत्तावपि मूले पश्यन्तु। लघिः भोजननिवृत्तौ अपि नाम भोजनस्य निवृत्तिः, भोजनं न क्रियते यदा तस्मिन् अर्थे अपि लघि इति धातुः प्रयुज्यते। यथा उदाहरणाय अहं तु अद्य लङ्घे नाम उपवासादिना नाम भोजनादिकं त्यक्त्वा उपवासं करोमि इति भावः सम्यक्। तर्हि तत्र लघि इति वर्तते अग्रे धातुः। एवं तत्र नुमागमः भवति, अर्थविषये चर्चा कृता तावदेव। नाम प्रकृते अयं भोजनत्यागार्थे अपि वर्तते, गत्यर्थकस्तु अस्ति एव, भोजनत्यागार्थे अपि अस्ति एव। अतः परन्तु रूपेषु तु भेदो नास्ति, रूपाणि तु समानानि भवन्ति। व्याख्याता कथयति निवृत्तिः विमुखी भवनं, नाम भोजनस्य निवृत्तिः, नाम निवृत्तिः इत्यनेन किं गृह्यते, मुखी भवनम् इति भावः, विमुखी भवनम् इति। लङ्घते न भुङ्क्ते इत्यर्थः। लङ्घते इत्यस्य कोऽर्थः, न भुङ्क्ते इति अर्थो भवति सम्यक्। ततः अग्रे कथयति अघीति नाम अग्रिमः धातुः इदानीम् उच्यमानः वर्तते तत्र, परन्तु वयम् अधुना लघि इति धातोः रूपाणि वदामः सम्यक्। यतोहि लघि इत्येव अत्र अन्तिमः दृश्यते। अघि इति व्याख्यात्रा यदारब्धं तत्तु अग्रे वर्तते, तस्य चर्चा अग्रे भविष्यति सम्यक्। अतः प्रकृते लघि इत्यस्य धातोः रूपाणि वदामः। भवतु तत्र अघि इत्यस्य लघि इत्यस्य लङ्घते इति रूपं लटि। लङ्घते लङ्घेते लङ्घन्ते लङ्घसे लङ्घेथे लङ्घत्वे लङ्घे लङ्घावहे लङ्घामहे एवं रीत्या सम्यक्। तत्र नाम लिटि कथं रूपाणि इति चेत् ललङ्घे इति एवं खलु, द्वित्वादिकं सर्वं विधाय वनवः। अतः तत्र ललङ्घे ललङ्घाते ललङ्घिरे ललङ्घिषे ललङ्घाथे ललङ्घिध्वे ललङ्घे ललङ्घिवहे ललङ्घिमहे सम्यक् इति। तत्र लिट् लकारः लृटि लङ्घिता लङ्घितारो लङ्घितारः लङ्घितासे लङ्घितासाथे लङ्घिताध्वे लङ्घिताहे लङ्घितास्वहे लङ्घितास्महे सम्यक्। लृटि लङ्घिष्यते लङ्घिष्येते लङ्घिष्यन्ते लङ्घिष्यसे लङ्घिष्येथे लङ्घिष्यत्वे लङ्घिष्ये लङ्घिष्यावहे लङ्घिष्यामहे। लुटि लङ्घतात् लङ्घेत् नैव लङ्घतां लङ्घेतां लङ्घन्तां लङ्घस्व लङ्घेतां लङ्घत्वं लङ्घै लङ्घावहै लङ्घामहै। लङ्लकारः अलङ्घता अलङ्घेताम् अलङ्घन्त अलङ्घताः अलङ्घेताम् अलङ्घत्वम् अलङ्घे अलङ्घावहि अलङ्घामहि सम्यक्। ततः तत्र लिङ्लकारे लङ्घेत लङ्घेयातां लङ्घेरन् लङ्घेताः लङ्घेयाथां लङ्घेरन्
लङ्घेध्वं लङ्घेय लङ्घेवहि लङ्घेमहि आशीर्लिङ्गकारे लङ्घिशीष्ट लङ्घिषीयास्तां लङ्घिषीरन् लङ्घिशीष्ठाः लङ्घिषीयास्थां लङ्घिषीध्वं लङ्घिषीय लङ्घिषीवहि लङ्घिषीमहि लुङ्लकारे तत्र अलङ्घिष्ट अलङ्घिषाताम् अलङ्घिषत अलङ्घिष्ठाः अलङ्घिषाताम् अलङ्घिषाथाम् अलङ्घिध्वम् अलङ्घिषि अलङ्घिष्वहि अलङ्घिष्महि लृङ्लकारे अलङ्घिष्यत अलङ्घिषेताम् अलङ्घिष्यन्त अलङ्घिष्यथाः अलङ्घिषेथाम् नैव आम् सम्यक् पुनः वदामि अलङ्घिष्यत अलङ्घिष्येताम् अलङ्घिष्यन्त अलङ्घिष्यथाः अलङ्घिष्येथाम् अलङ्घिष्यध्वम् अलङ्घिष्ये अलङ्घिष्यावहि अलङ्घिष्यामहि सम्यक् एवं रीत्या अत्र रूपाणि भवन्ति। तदनन्तरं तत्र अग्रे अग्रिमः धातुः द्रष्टव्यः लघि इति धातोः अपि रूपाणि उक्तानि। आम् अत्र गत्यर्थकेषु एषः नाम 15 परिगणितेषु एषः अन्ते अत्र पठितः। अधुना अग्रिमः धातुः द्रष्टव्यः तत्र अघि इति अस्ति। अघिवघि मघि गत्याक्षेपे इति अघिवघि मघि अघिवघि मघि कति त्रयः वर्तन्ते व्याख्याता कथयति त्रयोऽपि चतुर्थान्ताः इदितः नाम एते त्रयः अपि धातवः चतुर्थान्त नाम क ख ग घ नाम कवर्गस्य चतुर्थः अत्र वर्तते इदिताः इदितश्च नाम इत् येषां ते इदितः अथवा इत् येषां ते इदितः अतः इदित्वान् नुं भविष्यति इति तु विषयः अत्र स्पष्टः सम्यक्। तर्हि तत्र एकैकस्य अत्र विद्यमानस्यापि रूपाणि अधुना कथयामः। तथा हि तत्र कः परिगणितः प्रथमतया अघि इत्यस्य कथं तर्हि लट्लकारः अङ्घते एवं खलु यतोहि इदित्वान् नुं भविष्यति अङ्घते अङ्घेते अङ्घन्ते तत्र मूले अपि प्रदत्तं वर्तते पश्यन्तु तत्र इतः आरब्धः खलु एते धातवः अघि वघि मघि गत्याक्षेपे अग्रे उक्तम् आक्षेपो निन्दा एवं खलु ततश्च गतौ गत्यारम्भे च इत्यन्ये नाम एते त्रयः धातवः गतौ अपि च गत्यारम्भे नाम गतेः आरम्भार्थे अपि एते प्रयुज्यन्ते तदनन्तरम् अङ्घते इति रूपं दत्तं वर्तते सम्यक्। आम् तर्हि अङ्घते अङ्घेते अङ्घन्ते अङ्घसे अङ्घेते अङ्घध्वे अङ्घे अङ्घावहे अङ्घामहे सम्यक्। तत्र लिटः एकं रूपं मूले प्रदत्तं वर्तते आनङ्घः इति तत्र कथयति व्याख्याता आनङ्घ इति नाम तस्मान् नुड्द्विहलः इत्यनेन नुडागमः भवति एषा च व्यवस्था अस्माभिः पूर्वं पठिता वर्तते। अतः कथं रूपाणि आनङ्घे आनङ्घाते आनङ्घिरे आनङ्घे आनङ्घिषे आनङ्घाते आनङ्घिध्वे आनङ्घिषे नैव आनङ्घे आनङ्घिवहे आनङ्घिमहे एवं रीत्या लिटि रूपाणि। आम् लुट् अङ्घिता अङ्घितारो अङ्घितारः अङ्घितासे अङ्घितासाथे अङ्घिताध्वे अङ्घिताहे अङ्घितास्वहे अङ्घितास्महे सम्यक्। तदनन्तरं लृट् अङ्घिष्यते अङ्घिष्येते अङ्घिष्यन्ते अङ्घिष्यसे अङ्घिष्येथे अङ्घिष्यध्वे अङ्घिष्ये अङ्घिष्यावहे अङ्घिष्यामहे सम्यक्। तदनन्तरं लोट् अङ्घताम् अङ्घेताम् अङ्घन्ताम् अङ्घस्व अङ्घेथाम् अङ्घध्वम् अङ्घै अङ्घावहै अङ्घामहै लङ् आडागमः भविष्यति आङ्घत आङ्घेताम् आङ्घन्त एवं खलु आङ्घथाः आङ्घेथाम् आङ्घध्वम् आङ्घे आङ्घावहि आङ्घामहि सम्यक्। विधिलिङ्गि अङ्घेत अङ्घेयाताम् अङ्घेरन् अङ्घेथाः अङ्घेयाथाम् अङ्घेध्वम् अङ्घेय अङ्घेवहि अङ्घेमहि सम्यक्। आशीर्लिङ्गि अङ्घीषीष्ट अङ्घीषीयास्ताम् अङ्घीषीरन् अङ्घीषीष्ठाः अङ्घीषीयास्थाम् अङ्घीषीध्वम् अङ्घीषीय अङ्घीषीवहि अङ्घीषीमहि सम्यक्। तदनन्तरम् अग्रे तत्र आङ्घि एवं खलु एतद्
कः लकारः जातः आशीर्लिङ्गे इदानीं लुङः रूपाणि कथम् आङ्घिष्ट आङ्घिषाताम् आङ्घिषत आङ्घिष्ठाः आङ्घिषाथाम् आङ्घिढ्वम् आङ्घिषि आङ्घिष्वहि आङ्घिष्महि लृङि आङ्घिष्यत आङ्घिषेताम् आङ्घिष्यन्त आङ्घिष्यथाः आङ्घिष्येथाम् आङ्घिष्यध्वम् आङ्घिष्ये आङ्घिष्यावहि आङ्घिष्यामहि सम्यक् इति अङ्घ नाम अघि इत्यस्य रूपाणि इमानि अत्र सम्पन्नानि अधुना अग्रे कः धातुः अस्ति वघि व्याख्याता कथयति वङ्घते इति मूले अपि वङ्घते इति एकं रूपं दत्तं कथयति इदित्वान् नुम् इति तर्हि लटि कथं रूपाणि वङ्घते वङ्घेते वङ्घन्ते वङ्घसे वङ्घेते वङ्घत्वे वङ्घे वङ्घावहे वङ्घामहे सम्यक् अग्रे व्याख्याता कथयति लिटि तु ववङ्घ इति रूपं सम्यक् एवं खलु अग्रे पुनरपि कथयति नाम ववङ्घे इति भवति इति भावः सम्यक् अग्रे कथयति वादित्वात् नाम वकारादित्वं वर्तते संयुक्तहल्मध्यस्थत्वात् नाम संयुक्तहल् मध्ये वर्तते संयोगान्तपरत्वेन लिटः कित्वा भावाच्च एवं खलु संयोगान्तपरत्वेन लिटः कित्वा भावाच्च एत्वाभ्यासलोपो न नाम पश्यन्तु कति कारणानि सन्ति वादित्वम् एकं कारणं संयुक्तहल्मध्यस्थत्वं वर्तते इति द्वितीयं कारणं संयोगात् परत्वेन लिटः कित्वं च तृतीयं कारणं लिटः कित्वा भावः च तृतीयं कारणं वादित्वात् इति अवगतं वा न शसदवादिगुणानाम् इति स्मर्तव्यं सम्यक् एवं परन्तु तद् एकमेव अत्र कारणं नास्ति अत्र तु बहूनि कारणानि सन्ति अतः एत्वाभ्यासलोपौ अपि प्रकृते न भवतः इति भावः सम्यक् तर्हि रूपाणि एकवारं वदामः आं तर्हि तत्र वन्दते नैव वङ्घते वङ्घेते वङ्घन्ते वङ्घसे वङ्घेते वङ्घध्वे वङ्घे वङ्घामहे वङ्घामहे लटि तु मया पूर्वमपि उक्तानि लिटि वदामः ववङ्घे ववङ्घाते ववङ्घिरे ववङ्घिषे ववङ्घाथे ववङ्घिध्वे ववङ्घे ववङ्घिवहे ववङ्घिमहे सम्यक् तदनन्तरं ततः अग्रे भवति लुट् लकारः वङ्घिता वङ्घितारो वङ्घितारः वङ्घितासे वङ्घितासाथे वङ्घितासाथे वङ्घिताध्वे वङ्घिताहे वङ्घितास्वहे वङ्घितास्महे लृट् वङ्घिष्यते वङ्घिष्यते वङ्घिष्यन्ते वङ्घिष्यसे वङ्घिष्येथे वङ्घिष्यध्वे वङ्घिष्ये वङ्घिष्यावहे वङ्घिष्यामहे लङ् नैव लोट् वङ्घतां वङ्घेतां वङ्घन्तां वङ्घस्व वङ्घेतां वङ्घध्वं वङ्घै वङ्घावहै वङ्घामहै सम्यक् तदनन्तरम् अवङ्घत अवङ्घेताम् अवङ्घन्त अवङ्घथाः अवङ्घेताम् अवङ्घध्वम् अवङ्घे अवङ्घावहि अवङ्घामहि विधिलिङ् वङ्घेत वङ्घेयातां वङ्घेरन् वङ्घेथाः वङ्घेयाथां वङ्घेध्वं वङ्घेय वङ्घेवहि वङ्घेमहि सम्यक् आशीर्लिङ्गि वङ्घिषीष्ट वङ्घिषीयास्तां वङ्घिषीरन् वङ्घिषीष्ठाः वङ्घिषीयास्तां वङ्घिषीध्वं वङ्घिषीय वङ्घिषीवहि वङ्घिषीमहि लुङि अवङ्घिष्ट अवङ्घिषाताम् अवङ्घिषत अवङ्घिष्ठाः अवङ्घिषाथाम् अवङ्घिढ्वम् अवङ्घिषि अवङ्घिष्वहि अवङ्घिष्महि सम्यक् लृङि अवङ्घिष्यत अवङ्घिष्येताम् अवङ्घिष्यन्त अवङ्घिष्यथाः अवङ्घिष्येथाम् अवङ्घिष्यध्वम् अवङ्घिष्ये अवङ्घिष्यावहि अवङ्घिष्यामहि इति इमानि रूपाणि च अत्र सिद्धानि भवन्ति तर्हि मघि अर्थात् नैव वघि वघि अर्थात् तत्र दशाधिकशततमः यः धातुः तावत्पर्यन्तम् अस्माभिः पठितम् इतः मघि इति धातोः आरभ्य वयम् अग्रे रूपाणि तत्र पठिष्यामः सम्यक् इदानीं सर्वाणि रूपाणि अत्र वक्तव्यानि भवन्ति इति कृत्वा मूलस्य किञ्चित् मन्थरं गतिः अग्रे भविष्यति तथापि वयम् अवश्यं सर्वेषां धातूनां रूपाणि वदिष्यामः अस्तु एवञ्च प्रकृते
मङ्गलं कुर्मः। एतं पाठम् उपसंहरामः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च भुवादिप्रकरणस्य अस्माकं क्रमे सप्तषष्टितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।